नमो नमः मंगलाचरणम् आचरामः। ओम सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांतिः। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहम् पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीं लघुसिद्धान्तकौमुदीं। गतकक्षायाम् अस्माभिः किं पठितम्? ओत् इति सूत्रं पठितं। तस्य संक्षेपेण परिचयं पुनः करोमि। ओत् इति शब्दस्य इति सूत्रस्य अर्थः अस्ति ओदन्तो अथवा ओदन्तः निपातः यः भवति सः प्रगृह्यसंज्ञकः स्यात्, तस्य प्रगृह्यसंज्ञा भवेत् इति अर्थः। निपातः कः अथवा कस्य कस्य निपात संज्ञा भवति इति चेत् चादयो सत्वे इति एकं सूत्रं वर्तते। चादिगणः यः तत्र पठिते ये शब्दाः वर्तन्ते तेषाम् अथवा तेषु एक अच् यस्य भवति सः निपात। तथा च प्रादयः इति सूत्रेण प्रादिगणस्थाः ये शब्दाः तेषामपि निपातसंज्ञा भवति। तेषु सर्वेषु अपि निपातसंज्ञकेषु यः शब्दः ओदन्तो भवति, ओदन्तो नाम यस्य अन्ते ओकारः अस्ति, ओकारः अस्ति, तस्य का संज्ञा? प्रगृह्यसंज्ञा भवति। उदाहरणं किम् इति चेत् अहो ईशा इति उदाहरणम्। अहो ईशा। अस्मिन् उदाहरणे अहो इति शब्दस्य निपातसंज्ञा वर्तते। कस्मात्? अयं शब्दः चादिगणे पठितः अस्ति इति कृत्वा तस्य निपातसंज्ञा। अस्तु, निपातसंज्ञा अस्ति, तस्य किं फलम्? उच्यते यदि ओकारान्त कश्चन निपातसंज्ञकः कश्चन शब्दः वर्तते चेत् तस्य ओकारान्तस्य शब्दस्य प्रगृह्यसंज्ञा अपि भवति इति अर्थः। अहो इत्यस्य अधुना प्रगृह्यसंज्ञा अभूत्। प्रगृह्यसंज्ञायाः फलं किं? प्लुतप्रगृह्या अचिनित्यम्। अहो प्लस ईशा, अत्र प्रकृतिभावः भविष्यति, सन्धिकार्यं न भविष्यति इति अर्थः। अहो ईशा तथैव अवशिष्यते। तदेव पुनः प्रतिपादितम् आसीत् अग्रिमं सूत्रम्। अग्रिमं सूत्रं किं? सम्बुद्धौ शाकल्यस्येतावनार्षे इति। नाम किं? यदि सम्बुद्धिनिमित्तक ओकारः विकल्पेन प्रगृह्यसंज्ञकः भवति, निमित्तं किमस्ति? अवैदिके इतौ परे सति। नाम लौकिक इति शब्द परे सति इति वक्तव्यम्। इति शब्दे परे। उदाहरणं किं? प्रथमम् उदाहरणं दीयते। विष्णो, हे विष्णो इति। विष्णु इति शब्दः संबोधननिमित्तकः अस्ति, तत्र ओकारः अपि अस्ति। सम्बुद्धिनिमित्तकः स्यात्, तत्र बहवः शब्दाः तु सर्वेषां शब्दानां संबोधनं तु भवत्येव, किन्तु संबोधनं तादृक् स्यात् यस्य अन्ते ओकारः भवेत्। अधुना अत्र विष्णु इति शब्दः अस्ति, तस्य अन्ते ओकारः अपि अस्ति। सः ओकारः प्रगृह्यसंज्ञां लभते। कदा? निमित्तं किम्? उच्यते अवैदिके इतौ परे। मीन्स व्हाट? इफ देर इज अ विष्णु शब्द in sambodhana or ending with okara and followed by iti shabda, and that iti shabda should not be Vedic.
it should be laukika iti shabda. Okay, so that Vishnu shabda will get pragriya saudhnya, and what is the prayojana or phalam of pragriya saudhnya? You all know, pluta pragriya अचिनित्यम अनेन सूत्रेण नित्यं प्रकृति भावः भवति, संधि कार्यं न भविष्यति, किंतु अस्मिन् सूत्रे एव उक्तं वा प्रकृति भावः एव विकल्पेन भवति। नाम किं, यस्मिन् पक्षे प्रकृति भावः प्रगृह्य संज्ञा तत्र प्रकृति भावः कर्तव्यः, द्वितीय पक्षे प्रगृह्य संज्ञा एव नास्ति, प्रगृह्य संज्ञा नास्ति इति कृत्वा प्रकृति भावः अपि तत्र न भवति इति अर्थः। प्रकृति भावः न भवति इति कृत्वा विष्णु प्लस इति सामान्यतया किं सूत्रं तत्र प्रवर्तते, यचो यवा यावः, तस्यापि विकल्पात्मकम् एकम् अपरं सूत्रम् आसीत्, लोपशाकल्यस्य, तेन सूत्रेण विष्ण इति द्वितीयं रूपं भवति, यस्मिन् पक्षे अयादि आदेशः क्रियते तत्र तु विष्णविति इति त्रीणि रूपाणि अस्माभिः साधितानि। अस्तु, अधुना अग्रिमं सूत्रं प्रति गच्छामः। मय ऊय ओवा इति एकं सूत्रं पठितमासीत्। अस्य अर्थः कः? मयः परस्य ऊयः वकारादेशो भवति विकल्पेन, किंतु कदा, निमित्तं किम् इति चेत् अचि परे सति। आदेशः कः? वः, वः नाम किं? वकारादेशः। कस्य स्थाने भवति? उयः नाम उकारस्य स्थाने। कदा भवति? निमित्तं किम्? अचि। उदाहरणं किम् उच्यते? किम् उ उक्तं, तत्र मकारः अस्ति, किम् इत्यत्र मकारः अस्ति, मकारात् परे उयः संबंधी उकारः अस्ति, अयम् उ तत्र निपात इत्यादिकं स्यात्, तस्य स्थाने वकारादेशः भवति, वः भवति, अत्र वकारः कर्तव्यः, किन्तु कदा? अचि परे सति। उक्तम् इत्यत्र अच् अस्ति, स्वरः अस्ति इति कृत्वा उकारस्य स्थाने वकारः भवति। तेन किं? किम् उक्तम् इति रूपं भवति। अस्तु, अयं वकारादेशः अपि वा उक्तम् आसीत्, वा नाम किं? विकल्पेन। यस्मिन् पक्षे वकारादेशः न भवति तत्र किं? सः उकार मकार मध्ये गमिष्यति, किमु इति भवति, प्लस उक्तम् इति अवशिष्यते। तत्र उ इत्यस्य निपात संज्ञा अस्ति। कस्मात्? सः उकारः चादिगणे पठितः वर्तते, अ आ इ ई उ उ इति तत्र चादिगणे उकारः लभ्यते। निपात एका जनाङ् इति सूत्रेण तस्य का संज्ञा भवति? प्रगृह्य संज्ञा। प्रगृह्य संज्ञायाः फलं किं? लुत प्रगृह्य अचिनित्यं, नाम तत्र नित्यं प्रकृतिभावः भवति इति अर्थः। अत्र सन्धिकार्यं न कर्तव्यं, किमूक्तम् इति न वक्तव्यं, सन्धिकार्यं नास्ति तत्र प्रकृतिभावः अस्ति। अस्तु, इदमपि सूत्रं सरलमासीत्। अधुना अग्रिमं सूत्रं प्रति गच्छामः। इको असवर्णे शाकल्यस्य रस्वश्च इति सूत्रम्। सूत्रार्थः कः? पदान्ताः इकः ह्रस्वा वा स्युः कदा? असवर्णे अचि परे सति। सरलं सूत्रमस्ति इदमपि। यदि पदान्त शब्दः वर्तते, शब्दः वर्तते यस्य पदसंज्ञा अस्ति, तस्य शब्दस्य अन्ते यदि इक् प्रत्याहारस्थः कश्चन वर्णः वर्तते, इक् प्रत्याहारे के वर्णाः आगच्छन्ति? इक् प्रत्याहारे ऐ उन् रिल् रिक् ए ओं स्मरन्ति खलु?
माहेश्वरसूत्राणि। हा, तत्र इक् प्रत्याहारे के वर्णाः भवन्ति? इ उ रु लृ। इ उ ऋ लृ एते। पदस्य अन्ते यदि ह्रस्वो वा दीर्घो वा इ उ ऋ लृ इति वर्तते चेत् तस्य किं भवेत्? ते सर्वेपि ह्रस्वाः भवेत्। यदि पदस्य अन्ते इ वर्तते सः ह्रस्वः भवति, पदस्य अन्ते उ अस्ति चेत् सः ह्रस्वः भवति। किन्तु कदा इति प्रश्नः उच्यते असवर्णे अचिपरे। अधुना सवर्ण इत्यस्य अर्थः कः? एकं सूत्रं पठितमासीत् संज्ञाप्रकरणे। सवर्णसंज्ञां यः विदधाति तत् सूत्रं स्मर्तव्यम्। तुल्य इति तस्य आरम्भः स्मर्यते वा केनचित्? तुल्यास्य प्रयत्न समथिंग। हाँ, तुल्यास्य प्रयत्नं सवर्णं। सवर्णम्। हाँ, तुल्य तथा आस्यं नाम स्थानं, यस्य स्थान तथा प्रयत्नः समानः अस्ति। तुल्य नाम समानः अस्ति, तस्य परस्पर सवर्णसंज्ञा भवति। उदाहरणं किम्? इकारस्य, दीर्घ इकारस्य, ह्रस्व इकारस्य, दीर्घ इकारस्य सवर्णसंज्ञा, इकारस्य यकारस्य सवर्णसंज्ञा, प्रयत्नसाम्यात् स्थानसाम्यात् तद् द्रष्टव्यम्। अस्तु, अधुना असवर्णे अचिपरे स्यात् नाम किं? विजातीयस्वर परे सति इकारस्य पुरतः इकार एव न आगच्छेत्, अन्यथा तत्र दीर्घादेशो भवति इति। अस्तु, उदाहरणं किम् अस्मिन् विषये चेत् उदाहरणं प्रथमं दर्शयामि। एकनिमेषम्। उदाहरणं तु चक्रीन् इति शब्दः वर्तते। चक्रीन् इति शब्दः, हाँ, अधुना तस्य प्रथमा विभक्ति एकवचनं यदि पश्यामः चेत् चक्री, यथा योगिन् इति शब्दः तस्य योगी, ज्ञानिन् इति शब्दः तस्य ज्ञानी, दीर्घः भवति। तथैव चक्रीन्, चक्रं यस्य अस्ति इति चक्रीन्, तस्य प्रथमा विभक्ति एकवचनं भवति चक्री। अधुना अयं शब्दः दीर्घ इकारान्तः अस्ति, चक्री इति। पदान्त तत्र इक् प्रत्याहारस्थः इकारः अस्ति, सः ह्रस्व भवेत् वा दीर्घ भवेत् तत्र समस्या नास्ति, दीर्घः अस्ति। अधुना तस्य किं भवति? ह्रस्वः भवति। कदा भवति? निमित्तं किं तस्य ह्रस्वकरणार्थम्? असवर्णे अचिपरे। चक्री प्लस अत्र, अत्र इत्यस्मिन् शब्दे अकारः तु विद्यते, सः इकारस्य सवर्ण अस्ति वा? सवर्णी अस्ति वा? नास्ति। इकारस्य स्थानं कण्ठ खलु? कण्ठस्थानं वर्तते इकारस्य। इकारस्य तालुस्थानं ज्ञात्वा मया पृष्टं कियत् ध्यानं भवन्तः यच्छन्ति। अकारस्य कण्ठस्थानं, इकारस्य तालु इति स्थानं। नाम किम्? इकारः तथा अकारः ते अथवा तौ असवर्णौ वर्णौ स्तः खलु? अधुना इकारस्य पुरतः स्वरः अस्ति, स्वरः तु अस्ति किन्तु असवर्ण अस्ति, अतः तस्य इकारस्य स्थाने ह्रस्व इकारः भवति विकल्पेन इति अर्थः। नाम किम्? अधुना अत्र किं भविष्यति? चक्री प्लस अत्र। अवगतं? सरलमस्ति खलु? यदि तत्र पदान्त कश्चन शब्दः वर्तते, तस्य अन्ते यदि इक् प्रत्याहारस्थः कश्चन वर्णः भवेत्, ह्रस्वः भवेत् अथवा दीर्घः भवेत्, तस्य पुरतः यदि असवर्णः अच् स्वरः परे आगच्छति चेत् तस्य पदान्त इकः ह्रस्वः भवति इति अर्थः। अधुना प्रश्नः भवतां मनसि उदेत्। कः प्रश्नः?
यदि पदान्त इक् अस्ति सः यदि ह्रस्वः अस्ति चेत् पुनः कथं ह्रस्वं कर्तव्यम् इति प्रश्नः स्यात् खलु। यदि ह्रस्वः अपि क्रियते तस्य फलं किम् इति प्रश्नः मनसि स्यात्। उच्यते तत्र एकः प्रसिद्धः न्यायः किं पर्जन्यवत् लक्षणप्रवृत्तिः। अस्य कः अर्थः? यदा यदा वर्षा ऋतौ वर्षा भवति, वर्षा कुत्र कुत्र भवति? यत्र यत्र जलं नास्ति तत्र तत्र एव भवति वा? यस्मिन् प्रदेशे जलं नास्ति तत्रैव भवति वा? तथा नास्ति। मृत् स्थले अपि वर्षा भवति, समुद्रे अपि वर्षा भवत्येव। नाम किं? यदि वर्षा भवति तदा सर्वत्र भवति, तथैव सूत्रस्य अपि लक्षणं भवति। अत्र ह्रस्वः कर्तव्यः चेत् सः पूर्वं ह्रस्वः स्यात् उत दीर्घः स्यात्, इतोपि पुनः शङ्का। अस्तु, यः शब्दः पूर्वमेव ह्रस्वः अस्ति, पुनः ह्रस्वकरणस्य किं प्रयोजनम्? उच्यते ह्रस्वविधिसामर्थ्यात् न स्वरसन्धिः। यदा ह्रस्वः क्रियते ह्रस्वकरणानन्तरं तत्र सन्धिकार्यं न कर्तव्यम् इति अर्थः। अत्रैव पश्यन्तु, चक्री इति दीर्घः शब्दः आसीत्, सः अधुना ह्रस्वः कृतः। अधुना ह्रस्वकरणानन्तरं तत्र यणादेशः प्रवर्तते, किन्तु यस्मिन् पक्षे चक्री इति शब्दस्य दीर्घः इति आसीत् तस्य यदा ह्रस्वः अभूत् तदा तत्र सन्धिकार्यं न कर्तव्यम् चेत् चक्री अत्र इति एकं भवति, एकं रूपं भवति, किन्तु ह्रस्वादेशः एव विकल्पेन भवति। वा इति उक्तं खलु, वा इति कथनेन तत्र विकल्पेन दीर्घस्य ह्रस्वः भवति अथवा पदान्तैकः ह्रस्वः भवति। अस्तु, चक्री प्लस अत्र यस्मिन् पक्षे ह्रस्वः न भवति तत्र किं करणीयं? तत्र चक्र्यत्र यणादेशः कर्तव्यः इति अर्थः। तामेव पङ्क्तिम् अत्र प्रतिपादितं। ह्रस्वविधिसामर्थ्यात् न स्वरसन्धिः। ह्रस्वं कृत्वापि यदि यण् एव भवति चेत् तस्य को लाभः? यदि अत्रापि यणादेशः प्राप्नुयात्, अत्रापि यणादेशः तु भवति एव, दीर्घे अपि यणादेशः प्राप्नोति, ह्रस्वे अपि यणादेशः प्राप्नोति चेत् ह्रस्वकरणस्य किं प्रयोजनम्? उच्यते ह्रस्वविधिसामर्थ्यात् न स्वरसन्धिः। तस्य एव अर्थः अत्र प्रतिपादितः। विकल्पेन प्रकृतिभावः भवति। कस्मिन् पक्षे? यस्मिन् पक्षे अस्माभिः ह्रस्वादेशः कृतः। अनेन सूत्रेण ह्रस्वादेशः यत्र क्रियते तत्र सन्धिकार्यं न कर्तव्यम्। यत्र ह्रस्वादेशः न भवति तत्र सन्धिकार्यं कृत्वा यणादेशादिकं कृत्वा अन्तिमं रूपं साधयामः। अस्तु, रूपद्वयं भवति। प्रकृतिभावे चक्री प्लस अत्र तथैव अवशिष्यते। प्रकृति अभावपक्षे तत्र चक्र्यत्र इति भवति। अपरम् उदाहरणं वदामि। योगी आगच्छति, योगी अस्ति, सः आगच्छति, योगी आगच्छति। अत्र पदान्तशब्द योगी इति शब्दः अस्ति, तस्य अन्ते दीर्घ इकारः अस्ति, दीर्घ इकारः। तस्य अनन्तरम् आ इति स्वरः वर्तते, असवर्णः वर्तते। इकारस्य तालु इति संज्ञा, आकारस्य कण्ठ इति स्थानम्, उभयोः स्थानं भिन्नम् इति कृत्वा असवर्णी आकारः परे वर्तते इति चेत् तत्र अनेन सूत्रेण इको सवर्णे शाकल्यस्य ह्रस्वश्च इति सूत्रेण तस्य योगी इति शब्दस्य ह्रस्व इकारः भवति। यथा चक्री अत्र तथैव योगी आगच्छति। ह्रस्व यत्र कृतः तत्र सन्धिकार्यं न भविष्यति, प्रकृतिभावः भविष्यति। योगी आगच्छति इति एकं रूपं भविष्यति। यत्र ह्रस्वादेशः न क्रियते तत्र यणादेशः, योग्यागच्छति इति। अस्तु, अधुना सूत्रार्थे
पदान्ताः इति किम् इति पदम् इति पंक्ति स्थापिता। तस्य को अर्थः उच्यते अस्मिन् सूत्रार्थे पदान्ताः इति किमर्थम् उक्तं केवलम् इकः रस्वाः वा स्युः असवर्णे अचि इति एव वक्तव्यं। किमर्थं पदान्ताः इति पदं तत्र स्थापितम् उच्यते यदा गौरी शब्दस्य रूपं साधयामः द्विवचनं तदा तत्र गौरी प्लस औ इति प्रत्ययः वर्तते। यावत् प्रत्ययं वयम् ऐड न कुर्मः तावत् तस्य पदसंज्ञा न भवति। यदि पदान्त इति शब्दः न उच्यते चेत् अत्रापि प्रकृतिभावः भविष्यति। प्रकृतिभावः भविष्यति चेत् गौर्यौ इति रूपमेव न साधयितुं शक्नुमः। किन्तु अस्माभिः गौर्यौ इति रूपं तु आवश्यकं, तत्तु इष्टं रूपं, तत् साधनार्थं तैः पदान्ताः इति पदं सूत्रार्थे स्थापितम्। ये क्लियर है ना? इसमें यदि कुछ पूछना है तो पूछ लीजिएगा। यदि क्लियर है तो ये पदांत वाला एग्जाम्पल आप प्लीज दोबारा समझा देंगे? हाँ, हिंदी में बताता हूँ अभी। थैंक यू। पदान्ताः इको रस्वा वा स्युः असवर्णे अचि, इस पूरे सूत्रार्थ में उन्होंने पदांत ये शब्द क्यों रखा? शंका ऐसी है कि आप केवल इतना पढ़िएगा इको रस्वा वा स्युः असवर्णे अचि, इतना केवल पढ़िएगा। ये एक्स्ट्रा पद आप क्यों डाल रहे हो, उसका क्या प्रयोजन है? इतनी शंका है। तो उत्तर ऐसे देते हैं, यदि हम इस सूत्रार्थ में पदांत ऐसा पद यदि ऐड नहीं करते, केवल इतना ही कहेंगे इको रस्वा वास्यु चेत, उस समय क्या हो जाएगा, गौरी प्लस विभक्ति प्रत्यय जो आते हैं वो यदि ऐड करते हैं ना, तो यहाँ हमें इकह दीर्घ इकारांत शब्द मिल गया, उसके आगे हमें स्वर भी मिल गया, असवर्ण वाला स्वर। तो यह वस्तुतः गौर्यौ ऐसा रूप हमें सिद्ध करना है। लेकिन यदि केवल इतना ही पढ़ेंगे इको रस्वा वाह स्युः इतना पढ़ेंगे तो यह प्रकृति भाव होने लग जाएगा, संधि कार्य ही नहीं होगा। संधि कार्य नहीं होगा तो गौर्यौ ये शब्द ही नहीं बनेगा, है कि नहीं? इसलिए हमने क्या शब्द पढ़ा, पदांत ऐसा होना चाहिए। वस्तुतः गौरी ये प्रातिपदिक है, जब तक औ प्रत्यय ऐड नहीं करते तब तक इसकी पद संज्ञा नहीं है। पद संज्ञा नहीं है, जहाँ जहाँ पद संज्ञा नहीं है वहाँ वहाँ ये सूत्र प्रवृत्त नहीं होगा। पदांत ही इक हो तब उसका रस्व बनेगा। ये तो पदांत है ही नहीं, ये तो प्रातिपदिक है, मूल शब्द है, नहीं होने के कारण वहाँ ये वाला सूत्र, इस सूत्र से रस्वादेश नहीं होगा। रस्वादेश नहीं होगा तो प्रकृति भाव भी नहीं होगा, ऐसा अर्थ। ठीक, थैंक यू। अगला वाला वही एग्जाम्पल कंटिन्यू होगा। सूत्र है अचो रहाभ्याम द्वे, एतादृशं द्वित्वकरणस्य एकं सूत्रम् अस्माभिः इको यनचि यणादेश प्रकरणे दृष्टम् आसीत्। द्वित्व विधायकम् एकं सूत्रम् आसीत्, तत्र स्मर्यते वा केनचित्? न स्मर्यते चेत् अस्तु, तस्य अधुना उपयोगः अपि नास्ति। अचोरहाभ्यां द्वे किं वदति इदं सूत्रम्? अचः पराभ्यां रेफ तथा हकाराभ्यां रकारात् तथा हकारात् परस्य विद्यमानः यः यर्, तस्य यरः द्वित्वं विकल्पेन भवेत्। मया किंचित परिवर्तनं कृत्वा उक्तं, सरलं कृत्वा उक्तं। यर प्रत्याहारस्थ कश्चन वर्णः यदि अग्रे वर्तते, कस्य अग्रे? रेफ तथा हकारस्य, रकारात् तथा हकारात् यदि यर प्रत्याहारस्थ कश्चन वर्णः भवेत् चेत् तस्य यर प्रत्याहारस्थ वर्णस्य द्वित्वं भवेत्। अधुना उदाहरणं पश्यामः, तेन स्पष्टं भविष्यति। तत्र एवम् अवगच्छन्तु। तत्र सर्वप्रथमतया स्वरः भवेत्, स्वरानन्तरम् अच् नाम स्वरः, स्वरात् परम् ऐदर् तत्र रकारः स्यात्, ऐदर् देर् शुड् बि र और ह आफ्टर अच्, and after that rakara or hakara there should be yar pratyahārastha varna.
Okay, then what would happen? Yar will get dvitvam. For example, अधुना गौर्यौ इति रूपम् अस्माभिः साधितमासीत्, तस्य द्वित्वकरणार्थम् इदं सूत्रम् आगच्छति। गौ इति शब्दः, गौ शब्दे तत्र अच् वर्तते खलु, औ इति अच् वर्तते, स्वरः वर्तते। अचः परे रकारः अस्ति वा, रकारः अस्ति, ऐदर् रकारः स्यात् और हकारः स्यात्, अत्र रकारः अस्ति। अस्तु, रकारात् परमपि किं स्यात्, यर् प्रत्याहारस्थः कश्चन वर्णः। यर् प्रत्याहारे किं किम् आगच्छति, हकारं विहाय सर्वाणि व्यञ्जनानि। अस्तु, तत्र यर् प्रत्याहारे यकारः अपि अस्ति इति कृत्वा तस्य यकारस्य किं करणीयं, द्वित्वं करणीयं। गौ र य द्वित्वं कृतं, यकारः आगच्छति, पुनः औ इति आसीत् अग्रे, तस्य गौर्यौ इति रूपं साधितं, तावदेव, किमपि विशिष्टम् अत्र नास्ति। तथैव आह्लादः, आह्लादः, अर्जुनः, अर्जुनः इति उभयतारूपं भवति। तत्र यदि कश्चन एतादृक् रूपं लिखति चेत् तत्र विवादं मा कुर्वन्तु। अनेन सूत्रेण अचोरहाभ्यां द्वे इति सूत्रेण इदमपि रूपं समीचीनमेव। अस्तु, इदं स्पष्टं सरलमस्ति इदम्। अस्तु, अग्रे सरामि। अत्र पङ्क्ति वर्तते, वार्तिकं वर्तते। वार्तिककारः वदति न समासे, समासे यदि अचः पराभ्यां रेफः वर्तते, ततः हकारः इत्यादिकं, हकारात् परं यदि यर् प्रत्याहारस्थ कश्चन वर्णः, तत्र द्वित्वं न कर्तव्यम् इति अर्थः। उदाहरणं किं, वापि प्लस अश्वः। तत्र वाप्याम् अश्वः, वस्तुतः इदं वार्तिकं गतसूत्रे पठनीयम् आसीत्। वापि गतसूत्रं किं वदति, यदि पदान्त शब्दः वर्तते, यदि शब्दः वर्तते तस्य अन्ते यदि इक् प्रत्याहारस्थ कश्चन वर्णः वर्तते, यथा इ उ ऋ, तस्य पुरतः असवर्णे अच् यदि आगच्छति, विजातीयस्वरः यदि आगच्छति चेत् विकल्पेन रस्वादेशः भवेत् इति पूर्वसूत्रस्य अर्थः। वार्तिककारः भवति, सः नियमः तु तत्र प्रवर्तेत यत्र समासः नास्ति। यत्र यत्र समासः अस्ति तत्र रस्वादेशः न कर्तव्यः, नाम प्रकृतिभावः अपि न भविष्यति इति अर्थः। उदाहरणं किं, वाप्याम् अश्वः इति समासः वर्तते, सः सुपा इति सूत्रेण। वाप्यम् अश्वः, भवन्तः अर्थं तु जानन्ति। यदा यदा समासः भवति तदा विभक्तिप्रत्ययानां तत्र लोपः भवति। यदा समासप्रकरणं पठिष्यामः तत्र पश्यामः। समस्तपदत्वात् तत्र किं न भवति, द्वित्वम् अपि न भवति। वस्तुतः एवं न वक्तव्यं, क्षम्यताम्, एतां पङ्क्तिं निष्कासयन्तु। तत्र वाप्यम् अश्वः अत्र अवशिष्यते वापि प्लस अश्वः। अत्र वस्तुतः तत्सूत्रेण रस्वादेशः प्राप्तः आसीत्। कस्य, वापि इत्यत्र विद्यमानः यः इकारः तस्य रस्वादेशः प्राप्तः आसीत्, किन्तु अत्र समस्तपदत्वात् तत्सूत्रस्य अत्र प्रवृत्तिः न भवति। कस्मात्, वार्तिककारः वदति न समासे, समासे सः नियमः न प्रवर्तते। न प्रवर्तते इति कृत्वा रस्वादेशः न भवति, रस्वादेशः न भवति, किन्तु यणादेशादिकं सन्धिकार्यं तु भवति एव। तेन वाप्यश्व इति रूपं साध्यते। अस्तु, अधुना अग्रिमं सूत्रम्, अन्तिमं सूत्रम् अस्य प्रकरणस्य, ऋत्यकः इति सूत्रम्। सरलमस्ति। ऋतिपरे सति पदान्ताः अकः प्राग्वद्वा। इदमपि सरलं। किं निमित्तमस्ति अत्र, ऋतिपरे,
रस्वरुकार रस्वरुकारे परे सति कस्य परे पदान्ताः अकः यदि शब्दः वर्तते तस्य अन्ते यदि अक् प्रत्याहारस्थ कश्चन शब्दः वर्तते तस्य अनन्तरं यदि ऋ आगच्छति चेत् किं प्राग्वत् कर्तव्यं। प्राग्वत् नाम किं? रस्वादेशः। उच्यते ब्रह्म प्लस ऋषिः इति उदाहरणं। ब्रह्म इति पदस्य अन्ते अक् प्रत्याहारस्थ कः वर्णः अस्ति? ब्रह्म इत्यस्मिन् शब्दे अक् प्रत्याहारस्थ कः वर्णः? सरलमस्ति, अकारः अस्ति। अस्तु, तस्मात् परं ऋति अस्ति वा? ऋकारः रस्वऋकारः अस्ति वा? अस्ति चेत् प्राग्वत् नाम किं? यत् पूर्वं सूत्रं दृष्टं तत् सूत्रवद् भवति। किं? रस्वादेशः भवति इत्यर्थः। वस्तुतः अत्र तु रस्वः एव अस्ति। ब्रह्म इत्यत्र तु रस्व एव अस्ति। अस्ति भवेत् पर्जन्यवत् लक्षणप्रवृत्तिः इति नियमः अस्माभिः अधीतः, इति न्यायः अधीतः। यद्यपि सः रस्वः पुनः रस्वादेशः क्रियते, तस्य फलं किं? रस्वविधिसामर्थ्यात् न स्वरसन्धिः। अत्र स्वरसन्धिः एव न भविष्यति, तथैव अवशिष्यते ब्रह्म प्लस ऋषि। किन्तु अत्रापि विकल्पेन प्राग्वत् वा इति उक्तं। विकल्पेन तत्र रस्वादेशः भवति। यत्र रस्वादेशः तत्र प्रकृतिभावः, यत्र रस्वादेशः एव नास्ति तत्र किं? ब्रह्म ऋषि। केन सूत्रेण इदं रूपं साध्यते? ब्रह्मर्षि इति रूपं केन सूत्रेण भवति? कः सन्धिप्रकारः? अन्म्यूट् कृत्वा वदन्तु। गुणसन्धि। गुणसन्धि सूत्रं स्मरन्ति वा? आद्गुणः प्लस उरनरपरः इति सूत्रस्य साहाय्येन आद्गुणः भवति। ब्रह्मर्षि इति रूपं तेन जायते। पदान्ताः इति किमर्थम् उक्तं? पुनः तादृक् एव तैः समस्या उत्थापिता। वदन्ति अस्मिन् सूत्रार्थे पदान्ता इति पदं किमर्थं स्थापितं? यदि पदान्ता इति पदं न उच्यते चेत् का हानि? उच्यते आ इत्यस्य पदसंज्ञा नास्ति। यदि पदान्ताः इति न उच्यते चेत् अत्रापि किं भविष्यति? रस्वः भविष्यति। यदा रस्वः भवति तदा अ प्लस रच्छति इति भविष्यति। प्रकृतिभावः भूत्वा तत्र सन्धिकार्यमेव न भविष्यति। इति कृत्वा तैः उक्तं पदान्ताः। अधुना अत्र आ प्लस रच्छत् अस्मिन् उदाहरणे ऋत्यकः इति सूत्रस्य प्रवृत्ति एव नास्ति। कस्मात्? आ इति पदसंज्ञकं नास्ति। ऋत्यकः इति सूत्रं कुत्र प्रवर्तते? यः शब्दः वर्तते पदान्तशब्दः स्यात्, पदस्य अन्ते अपि अकः स्यात्। अत्र अकः आसीत् किन्तु अस्य पदसंज्ञा एव नासीत्। इति कृत्वा इदं सूत्रम् अत्र न प्रवर्तते इति अर्थः। इदं सूत्रं न प्रवर्तते चेत् आद्गुणः इति सूत्रेण आर्च्छत् इति रूपं तु भवत्येव। अस्तु, इति कृत्वा इदम् अच् सन्धिप्रकरणम् अस्माभिः अद्य समाप्तम्। अस्य सम्पूर्णप्रकरणस्य आवर्तनं वयं मङ्गलवासरे खलु करिष्यामः, यथा भवद्भिः सोमवासरे कुर्मः। तथा अग्रिमं प्रकरणमपि तत्र प्रकरणस्य आरम्भं कुर्मः। अस्तु, मङ्गलाचरणम्। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शान्ति
ओम शांति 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 शांति। गुरुभ्यो श्री नमः। हरि गुरुभ्यो ओम। नमः। ओम श्री गुरुभ्यो नमः।